दिशाः सन्तु मह्यं। पयस्नानं समर्पयामि। पयस्नानं ते शुद्धोदकस्नानं, शुद्धबालः सर्वसिद्धबालो मणिबालस्थ आश्विनाः श्वेतः श्वेताक्षोरुणस्ते रुद्राय पशुपतये करणाजामा अपरिपारोद्रा नमो रूपाः पार्जन्याः। शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानं ते आचमनीयं जलं समर्पयामि। गन्धाम् ॐ मा गन्धद्वारां दुराधर्षां नित्यपुष्टां करीश्वरीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियाम् अच्छन्नमीमदन्तैहव प्रिया अदोखदस्तो खदशोभा नमो विप्राणविष्टया मबीजो दन्विन्द्रते हरिं माल्यादिनि सुगन्धीनि मालत्यादिनि वै प्रभो मयारितानि पुष्पाणि पूजार्थं प्रतिगृह्यताम्। पुष्पमालां।